भगवान विष्णु जी की कृपा प्राप्ति करने का संकटनाशक विष्णु स्तोत्र। जगत के पालनकर्ता और त्रिदेवों में से एक श्री हरि भगवान विष्णु जी के संकटनाशन विष्णु स्तोत्र का पाठ करने से सभी कष्टों से मुक्ति मिलती है, पुरुषार्थ की प्राप्ति होती है और सभी मनोकामनाएं पूर्ण होती हैं। नारद उवाच पुनरदैत्यं समायान्तं दृष्ट्वा देवाः सभासभाः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमहुः। देवाऊचुः नमो मतस्य कूर्माधिनानास्वरूपैः सदा भक्तकार्योध्यतायारतिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्ताय ते अस्तौ रमाभल्लवायासुराणां निहन्त्रे भुजङ्घारियानाय पीताम्बराय मकाधिक्रियापाककर्ते विकर्ते शरणाय तस्मै नतः स्मो नतः स्मः। नमो दैत्य सन्तार्पितामृत्यदुःखाचल ध्वंसधम्भोलये विष्णवे ते भुजङ्गेश तलपेशयायार्क चन्द्रद्विनेत्राय तस्मै नतः स्मो नतः स्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठे नरः स कदाचिन्न सङ्कष्टैः पीडयते कृपया हरेः। इति श्रीपद्मपुराणे ऋतुनारदसंवादे सङ्कष्टनाशनं नाम विष्णुस्तोत्रम्।